लोकिते रतासुरं मे नौमि कारणे गोष्ठी चक्रुर्मनोर्मां तदनन्तरे महातेजा व्यासी सोमहाय यशासुतशिषगणौ युक्तं समायातु हरिन्मस्मृणं सूतं चापि स्मालोकं सर्वशास्त्रार्थ प्राङ्गमं मुन्य सर्वेशं स्वमुतस्तु सौनकातपोधनासु अपि तान् साक्षा भक्त्या मुनिन् परम वैष्णवानां ननां दण्डवत् भूमौ सर्वधर्म विदाम्बरवरासने मुनिभिः तमयुवास सरसो मध्ये सर्वैशिषगणोवृतं तत्रोपविष्टतं तं सुतं सौनको मुनि च उत्तमं वर्धाञ्जलिं प्रवक्ष्य विन्वन्दितः महर्षे सर्वज्ञ कलिकाले समागते केनोपायनं भगवान् हरिभक्ति भृणानां कलकालो सर्वभविष्यन्ति पापक्रम प्रेरणा वेद विद्या विहीन च तेषां शरणं श्रेया कथं भवेत् क्लावनं गतात् प्राणालोका स्वल्पायु तथा निर्धना च भविष्यन्ति नाना पीडा प्रपीडिता प्रयासाद्यं सुकृतं शास्त्रे सुप्रथितं द्विजो तस्मात् कोऽपि करिष्यन्ति कालो न सुकृतं जना सुकृतेषु विनिष्टेषु प्रवृत्ते पापकर्मणि स्ववंशा प्रलयं सर्वे गमिष्यन्ति दुराशाया सर्वै अल्पवीतै च अल्पकालै च स उत्तम तथा यथा भवेन् पुण्यं तथा कथेव सूतं न जसोपदेशः पुण्यं पापमाकुर्ते जन सतत भाग्यवनं तर्जयति शास्त्रेषु निर्णय पुण्योपदेशि सदैव कथैव च विवर्जिता पापो न विरोधी च चत्वारो केशो उपमा ज्ञानं संप्राप्य संसारे प्रवेक्षति ज्ञानरूपी हरिपर्शनेव निक्षते ज्ञानरत्ने स युक्त पर्शन्तु किन्नरा सतु समग्र नरूपधरो वर्तेन तपसा किं वा प्रापते वा वाक्षितं फलं तत्सर्वं श्रोतुमिच्छामि कथे स्वमहामते तमेवम्नि शार्दूलवेदवेदाङ्ग प्राङ्गता त्वदृतैः वक्तान्नो यत्त्वं व्याशिक्षिता सुत उवाच धन्योऽसि त्वं मुनिश्रेष्ठ तमेव वैष्णवा अग्रणीयता समस्तलोकानां हितमीक्षसे सर्वदा शृणु शौनक वक्ष्यामि यत्त्वया श्रोतुमिष्यते नारदेव सम्प्रोक्ता भगवान् कमलापते तत्क्षुणोद्यं समाहितं बोले श्री सत्यनारायण भगवान की जय। एकदा नारदो योगी प्रानुग्रह कक्षावृटन विधानम लोकानामर्त लोकाम उपागम तदृष्ट्वा जना सर्वे नाना क्लेशवन्दिता नाना जोनिस्मुत्पन्ना क्लेशन्ते पापकृभैकेनोपायनं च तेषां दुःखनाशो भवेत् दुर्गमिति सञ्चित्य मनसा विष्णुलोकं गतस्तत्र नारायणं देवं शुक्लवर्णं चतुर्भुजं शङ्खचक्रधरं देवं वनमाला विभूषितं दृष्ट्वा तं देवदेवेशं स्तोत्रं सम्पचक्रमे नारद उवाच नमस्ते वाड्मान्वातीत्यतीतरूप शक्यते आदि मध्यांतहीनाय निर्गुणा गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशने श्रुत्वा ततो विष्णु नारदं प्रतिभासदा श्रीभगवान् उवाच किमर्थमागतोऽसि त्वं कियन्ते मनसि वृत्ते गते स्वमहाभागत सर्वं कथयामि ते नारद उवाच मृतलोके जना सर्वे नाना शोकसमन्विता नाना जोनिस्मुत्पन्ना क्लेशन्ते पापकर्मभिक्तात् तत्कथं स्मेनाथं लघुपायनं तत्सर्वं श्रोतुमिच्छामि कृपास्ति ते मयि श्री भगवान वाच साधु प्रश्नं त्वया वत्सलोकानुग्रह कक्ष्या यत्कृत्वा मुच्यते महासुना स्वबधामि तव्रतमस्ति महत् पुण्यं स्वर्गे मतर्जे च दुर्लभं कौसने माया विपरम्परां प्रकाश गृह्यते अधुना सत्यनारायणस्य एव व्रतं सम्य विधानता कृत्वा सद्य सुखं भुक्त्वा परयत्र मुक्षमा पुण्यतः श्रुत्वा भगवान् वाक्यं नारद पुनरवृत् नारद उवाच किं फलं किं विधानं च कृतं केन तद्व्रतं तत्सर्वं विस्तरात् ब्रूहि कदा कार्यं हि तद्व्रतं श्रीभगवानुवाच दुःखसुखादिशमनं धन्यधान विवर्धनं सौभाग्यसन्धति क्रमं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने तेजो भक्ति श्रद्धावन् समवन्दिता सत्यनारायणं देवं यजश्चैव निशामुखे बान्धवैर्ब्राह्मणैश्चैव सहितो धर्मं तत्प्रणोवेद्यं भक्तितो ददात् सपाद्यं भक्ति संयुक्तं ब्रह्मा फलं घृतं क्षीरं गुधमस्य च चूर्णकम् अभावे शाली चूर्णं वा शर्करा च गुणं तथा प्रसादनं सर्वभक्षाणि च कृत्यं निवेदयेत् विप्राय दक्षिणं दत्त्वा कथां श्रुत्वा जनैः ततः च बन्धुभिः सार्धं विप्राय प्रतिपादयेत् प्रसादं भक्षेत् भक्त्या निरुद्गीतादिकं चरेत् तथा च स्वगृहं
गच्छेत् सत्यनारायणम् स्मरणम् एवं क्रियते मनुष्याणां वक्षान् सिद्धिर्भवे ध्रुवं विशेषतः कलियुग न पायो अस्ति भूतले कथ्यं सम्यक् प्रवक्ष्यामि कृतं येन पुरा मुनि कश्चित् काशी प्रेरम्भे हासि द्विप्रवती निर्जन क्षुधा तृष्णाकुलो भूत्वा नित्यं बभ्राम भूतले दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मण प्रिय वृद्ध ब्राह्मण रूपेण प्रवक्ष द्विजं मद्रात् किमर्थं ब्रह्म से महिनीतं सदुक्तः सर्वं सोर्तुम् इच्छामि गच्छामि यदि रोचते विप्रवाच ब्राह्मणो ते दरिद्रोऽहं भिक्षार्थं वै ब्रह्मे महिमुपायं यदि जनासि कृपयां कथ्या प्रभो वृद्ध ब्राह्मण उवाच सत्यनारायणो देवाक्षिन्तार्थफलप्रदत्तस्य त्वं द्विशार्दूलपुरुषव्रता उत्तमं यत्कृत्वा सर्वदुःखोऽभ्यो मुक्तो भवति मानव विधानं च व्रतस्यापि विप्रं भाषत यत्न सत्यनारायणो वृत्तत्रैव धीयत ततः प्रातः करिष्यामि मनसि निश्चितमिति संचितः विप्रसो रात्रिनिद्रां न लब्धवान् ततः प्रातः समुत्थाय सत्यनारायण व्रतं करिष्यति संकल्पं भिक्षार्थं भगद्विज तस्मिन्निव दिने विप्र प्रचुरं द्रव्यं प्राप्तवान् तेनैव बन्धुभिः सार्धं स व्रतम् आचरे सर्वदुःखैर्मुक्तः सर्वसमुदितः स बभूव द्विश्रेष्ठो व्रतमस्य प्रभावतः ततः प्रभृति काले काले च मासी मासी घृतं व्रतं श्रीभगवान् उवाच नारायणस्य इदं व्रतं ज्ञात्वा द्विजो उत्तम शतानंद ब्राह्मणस्य कुटुम्बः स्वपूजनं सर्वपापविमुक्तो दुर्लभं क्षमापुण्यात् व्रतं च इदं यदा विप्रं पृथिव्यां संचरिष्यति तदेव सर्वदुःखं च मुनिजस्य विनश्यति। बोलिए श्री सत्यनारायण भगवान की जय। श्रीसूत उवाच नारायणेन उक्तं नरदाय महात्मने मया तत्कथितं विप्रं किं कथयामि ते शौनक उवाच ततो विप्रात् व्रतं केन पृथिव्यां चरितं तन्मुने तत्सर्वं श्रोतुमिच्छामि श्रद्धास्माकं प्रजायते। सूत उवाच शृणुध्वं मुनयः सर्वे तस्मादेनं कृतं भुवि कदा स द्विजवरो निजवितानुसारतः बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं तस्मिन्नेव काले तु काष्ठक्रेता समं समागम वही काष्ठ च संस्थाप्य विप्रस्य मंदिरं यौ क्षुधाया पीडितात्म च विप्रं दृष्ट्वा तथाविधं प्राणिपत्य द्विजं प्राकिमिदं क्रियते त्वया कृते फलमाप्नोति विस्त्राद् मे प्रभो विप्र उवाच सत्यनारायणस्य इदं व्रतं सर्वे शीतं व्रतं दुःखशोकादि समनं सर्वत्र विजयप्रदं दश प्रसादन में धन्य धनाधिकम तस्य तद्वचनं श्रुत्वा काष्ठकृता ते हर्षिता पापो जलं प्रसादं च भुक्त्वा तन्नगरं यौ सत्यनारायणं देवं चिन्तयन् स्थिरवान् स काष्ठं विकृतो ग्रामे प्राप्तये च अद्य यद्धनं तेन एव सत्यदेवस्य करिष्ये व्रता उत्तमम् इति सञ्चित्य मनसा काष्ठं धृत्वा तु मस्तके जगाम नगरे रम्ये धनिनां यत्र सन्ति तद्दिने काष्ठमूल्यं च द्विगुणं प्राप्तवान् असौ तथा प्रसन्नहृदयः सुपक्वं कदलीफलं शर्करा घृतदुग्धं गोधूमस्य च चूर्णकं कृतेव कत्रे स्वपाद्यं च गृहीत्वा स्वगृहं ततो बन्धून् समाह्य चकार विज्ञानं व्रतं तद्व्रतस्य प्रसादेन धनपुत्रावन्दितो अभवत् लोके सुखं भुक्त्वा च अन्ते सत्पुरं यौ यथान्य च प्रवक्ष्यामि शृणुध्वं मुनिश्च उत्तमा। बोलिए श्री सत्यनारायण भगवान की जय। श्री सूत उवाच यास्यदुल्का मुखो नाम नृपतिलभे बलीनां ब्रजितेन्द्र सत्यवादी दिवाल्यं प्रति दीने दीने धनं दत्त्वा दुजानं सन्तो सुधीवर्जा तस्य प्रमुग्धा च सरोजमन्दना सती भद्रशीला नदी तीरे सतस्य व्रतमाचरेते तस्मिन्नन्तरे तत्र साधुरेकः समागतः वाणिज्यार्थं बहुधन्यरत्नादिं परिपूरितानां संस्थाप्य तदीरे जगं तटं प्रति दृष्ट्वा सव्रतिनं भूपं प्रवक्ष्य विनिवन्दितः साधुर्वाच किमिदं कुरुष्वे राजनं भक्तियुक्तेन चेतसा प्रकाशं कृत सर्वं श्रोतुमिच्छामि साम्प्रप्तं राजोवाच पूजनं क्रियते साधु ततो नत्वा राजानं मधुरं वच सर्वं कथ्ये मे राजन् व्रतं एतत् करोम्याहं ममापि सन्दतिर्नयस्ति तस्माजायत ध्रुवं ततो निर्वृत्तं वाणिज्ञा सानन्दो गृहम् आगतः भर्जाय कथितं सर्वं व्रतं करुन् सन्ततिदायकं तदा
व्रतं करिष्यामि यदा मे सन्ततिर्भवेत् अल्पकाले गते तस्या भर्जा लीलावती सती गर्भयुक्ता आनंद चिंता अभवत् धर्मप्रायणा पुण्ये गर्भे ततो जाता बालिका च अति निर्मला दीने दीने वर्धमाना शुक्लपक्षे तथा सती दो बाणी सुताया च जातक्रमं समाचरेत नाम्ना कलावती च इति नामकरणं कृतं ततो लीलावती प्रास्वामिरं मधुरं च क्रोशिन किमर्थं प्रासङ्कल्पितं साधुर्वाच विवाह स्मयहस्यं करिष्यामि व्रतं प्रेयि इति भर्जं समावस्य जगाम नगरं प्रति तथा कलावती कन्या विपिमुवब्रीधे पितृवेश्म्यानिं दृष्ट्वा कन्यां तथा साधु नगरे सख्यभिः समुद्रिता द्रुतं दूतं प्रेषमासधर्मन्दिता विवाहार्थं च कन्यया ब्रह्मश्रेष्ठं विचरायतिनं ज्ञाप्ता दूतोऽसौ काञ्चन नगरं तस्मादेकं वाणिकपुत्रं समादयागतो हि दृष्ट्वा सुन्दरं बालं वाणिकपुत्रं गुणवन्दितं ज्ञातिभिः बन्धुभिः सार्धं परितुष्टेनं चेतसा दत्तवान् साधु राहुय कन्यां तस्मै विधानता ततो अभाग्यवशे तेन विस्मृतं व्रतमुत्तम विवाह तस्या तेन रुष्टो भवत् प्रभु अतः कालेन्वितो निजकरं विशारदा वाणिज्यं कक्षा श्रीगम जमामात्रे सहितो वाणिज्यरत्न सार प्रेरम भेगात्वा सिंधु समीपता वाणिज्यमाक्रो साधु मत्राश्रमताय तस्मिन्नेव काले तु सत्यनारायण प्रभु बृहस्पतिज्ञ मालोक्यं शापं तस्मै प्रदत्तवान् दारुणं कठिनं च समः दुःखं भविष्यति तस्मिन्नेव दिने राज्ञो धनं मदाय तस्करतेन एव वर्तमानायत पृष्ठदेशे विलोक्यं तत्पश्चात् वाक्यानां दूतानां दृष्ट्वा भीतेन चेतसा धर्म संस्थापत्रैव शीघ्रं लक्षिता ततो दूतास्म यात्रा सज्जनो वाणिक दृष्ट्वा निर्भरं बन्धात्वा नीतो वाणिसूतो हर्षयुक्ता धूमना ऊचूर्णिर्पस्मीपता तस्करौ द्वौ समानीतो विलोक्यं ज्ञाप्यं प्रभो तेनं ज्ञाप्ता शीघ्रं दृढं बन्धात्वा भूमवस्थाप्यामास तौ दुर्गे करागारे विचारितबली श्री सत्यनारायण भगवान की जय। श्रीसूतवाच माया सदेवस्य न श्रुवन्तेर्वच ततश्च तैर्धनं यक्ष गृहीतं चन्द्रकेतुनं ते तक्षापयश्च तयो गृहे भार्या च अतिदुहिता चौरेण अपहृतमं सर्वं गृहे च स्थितं धनम् आधिव्याधि समायुक्ता क्षुधि पापसा स्माकुलं चिंता भूत्वा बभ्राम गृहे गृहं कलावती कन्या बभ्राम प्रतिवाश्रमे एकस्मिन् दिवसे रात्रौ क्षुधार्ता द्विजमन्दिरं गत्वा पश्चात् व्रतं तत् सत्यनारायणस्य उपविश्य कथां श्रुत्वा परं प्रार्थितवत्यापि प्रसादं भक्षणं कृत्वा रात्रौ गृहं प्रति ततः कलावती कन्या पतर्ष्यामास तां भृशं पुत्री रात्रौ स्था कुत्र किं ते मनसि व्रते कन्या कलावती प्रामात्रं प्रतिसादरं द्विजाले व्रतं मादृष्टमं वाक्षिता सीदितं तत्श्रुत्वा कन्यावाकं व्रतं कर्तुं समुदता सा मुदा वाणिज्यभर्जं सत्यनारायणस्य व्रतं चक्रे सैव साध्वी बन्धुभिः स्वजनैः च भर्तृ जमामात्रौ क्षिप्रगच्छेतां निजाश्रमम् इति दिव्यं परम वव्रे सत्यदेवं पुनः पुनः प्राध च भर्तु जमातो क्षन्तु महर्षि वर्तेन संतुष्टो असौ सत्यनारायण प्रभु दर्शयामास स्वप्नं हि चन्द्रकेतुं निरपो उत्तमं वाणिज्यो मुख्य प्राप्त मुन्दिनो निरपश्च देवं धनं च तत्सर्वं गृहीतं यत् वाया अन्यो च त्वां न शयिष्यामि स्रराजं पुत्रगम्य भाष्य राजानं ध्यानगम्यो अभवत् प्रभु तथा प्रभासमये राजा स्वजनी च विश्वं सभा मध्ये प्रमंत्री जन्म मध्ये प्रतिबंधो महाजनो शीघ्रम उच्चदो वाणिक सुत इति राघवच श्रुतमुचित्वा महाजन समानीय निरपस्याग्रे प्राहुस्ते बिन्वन्दिता अनित्वदो वाणिकपुत्रो मुक्तो निकटबन्धना ततो महाजन्नत्वा चन्द्रकेतुं निरपस्योत्तमं सरन्तो प्रवृत्तान्तां भयविहालो राजा वाणिकसुतवीक्षं प्रवाच सादरं दैवात् प्राप्तं महदुःखमिदानीं नास्ति ते भयं तन्निकटसत्यागं क्षौरकर्माकारयित वस्त्रालङ्कारं दत्त्वा प्रीतोष निरपस्य तौ पुरस्कृत्य वाणिकपुत्रो सा असन्तोष्य भृशं पुराणितं यद्द्रव्यं द्विगुणीकृत्य दत्तवान् प्रवाच तौ ततो राजा गच्छ साधु निज आश्रमं राजानं प्राणिपत्यं प्रत्यागन्तव्यं त्वत्प्रसादतः इति उक्त्वा तौ महावैशो जगमतो सुगृहं प्रति बोलिए श्री सत्यनारायण भगवान की जय।
सूत उवाच कृतवान् साधु मङ्गलाचारपूर्वकं ब्राह्मणो धनं दत्त्वा तु नगरं किञ्चित् दूरं गते साधु सत्यनारायण प्रभो जिज्ञासां कृतवान् साधु किमस्ति नौ स्थितं ततो महाजन्यो मत्तो हेल्यां च प्रहस्य कथितं पृच्छसि भो दण्डिनः मुद्रां न इति किमक्षीलतापत्रादिकं चैव वर्तते तरणौ मम निष्ठुरं तद्वच श्रुत्वा सत्यं भवतो तो वचं मुक्त्वा गतः शीघ्रं दण्डितस्य समीपतः गत्वा स्थिता सिन्धुसमीपतः गते दण्डिनी साधु च क्रिय तदा उत्थितां तरणीं दृष्ट्वा विस्मयं प्रमवयौ दृष्ट्वा लतादिकं तन्मूर्छितो न पद्भुवि लब्धसंगो वाणी पुत्रो भ्रेषं चिंता अभवत् तदा दुहितं कांतो वचनं किमर्थं क्रियते शोकशापो तथा च दण्डिनां शक्यते सर्वं कर्तुं चत्र न संशयता क्षणं यावक्षिन्तार्थो भविष्यति जमा मातृवचनं श्रुत्वा स काशं गतस्तन् तदा दृष्ट्वा दण्डिनं भक्त्या नत्वा प्रवाच सादरं क्षमस्व च अपराधमुक्तं सनिधौ एवं पुनर्नात्वा महाशोकाकुलो अभवत् प्रवाच वचनं दण्डी बिल्पतन्तं विलोक्यं च मां रोदिं शृणु वा मे वाक्यं मम पूजाभिर्मुखममेक्षाया दुर्बुद्धे लब्धं दुःखं मुहुर्मुहुः तत्श्रुत्वा भगवान् दो वाक्यं स्तोत्रं कर्तुं समुदिता साधुर्वाच तं माया मोहिता सर्वे ब्रह्मा स्त्रियः देवौ कसा न जानन्ति गुणं त्वम् आचर्यम् इदं प्रभो मूढोऽहं कथं जाने मोहिता ममाया प्रसीद पूजयिष्यामि यथा विस्तारे पुरावीतं यत्राहि मां शरणागतं तत्रैवान् दधे हरि ततो नाम समारुह्य दृष्ट्वा परिपूरितां हर्षेण अभूतपूर्णं सत्यदेव प्रसादता नाम संयोज्य यत्नेन स्वदेशगमनं कृतं ततो जीवमात्रं प्रापस्य रत्नपुरीं मम दूतं प्रेषमास निजवितस्य रक्षकं स दूतो नगरं गात्वा साधो भर्जां विलोक्यं प्रोवां विलोक्य वाक्षितं वाक्यं नत्वा वर्धांजलिं तदा आगतो बन्धुवर्गै च वीतै च भूर्भीता इति मातृवचा श्रुत्वा कृत्वा समाप्यं च प्रसादश्च परित्यज्य गतासोऽपि पतिं प्रति तेन रुष्टः सत्यदेवो भर्तारं तरणीं तथा संहृतजन्ये सार्धं जले तस्य अजायत कलावते कन्या विलोकनिज पतितं शोकेन माता युक्ता रुदन्ती च पतद्भुवि दृष्ट्वा तथाविधं कन्या विह्वलां पति दुःखिताम् भीतेन मनसा किमाश्चर्यितमिदं चिन्त्या मनसा ते सर्वे बहु परिवाहका ततो कलावती कन्या दृष्ट्वा बिल्ला अभवत् बिल्लापति दुःखेन च वृजानिकेन देन हिल्या चैव तत्कृतं सद्देवस्य महात्म्यं ज्ञातुं शक्यते इति उक्त्वा बिल्ला ततश्च स्वजन्ये च गृहीत्वा पादुकं तस्य अनुगन्तुं च मनोदधे कन्या चरितं दृष्ट्वा सभर्जाय स्वजनयति शोकेन सन्तप् चिन्त्यामास धर्मवन्दिता हृतं सत्यदेवेन भ्रान्तोऽयं सत्यममाया सत्यपूजां करिष्यामि यथा विभव विस्तारयति सर्वान् समाहूय कथितं मनोरथं नत्वा दण्डवत् भूमौ सत्यदेवं पुनः तथा सन्तुष्टः सत्यदेवो दीनानां परिपालक प्रोवाच वचनं च कृपया भक्तवत्सला तयक्त्वा प्रसादं कन्यापतिं द्रष्टुं समागता अतो अदृष्टो अभवत् तस्या कन्यकाया पतिध्रुवं गृहं गत्वा प्रसादं च भुक्त्वा च याति पुनः प्लब्धं भर्तृसुता साधु भविष्यति न सन्न्या कन्यकाया तादृशं वाक्यं श्रुत्वा गगनमण्डलात् क्षिप्रमेव गृहं गत्वा प्रसादं बुभूत् तत्पश्चात् पुनरागत्य सा ददर्श निजं पतितं तथा कलावती कन्या जगात् पितरं प्रति इदानीं याहि विलम्बं कुरुषे कथं तत्श्रुत्वा कन्यावाक्यं सन्तुष्टो अभूत् वाणिकसुता धन्यैर्बन्धुजनैः सार्धं जगाम निजमन्दिरम् मासी च सक्रांतो व्रतं गृहीत्वा यथा विधि लोके सुखं भुक्त्वा च अन्ते सत्पुरं यौ यथा अन्य च प्रवक्ष्यामि शृणोध्य मुनिश्च उत्तमं बोले श्री सत्यनारायण भगवान की जय। सूत उवाच यासि तुंग ध्वजो राजा प्रजापालं तत्पर प्रसादं
सदेवस्य त्यक्त्वा दुःखं वापम् एकदा सबनं गत्वा हत्वा बहुविधान् पशून् आगत्य भट्टमूलं च दृष्ट्वा स तस्य पूजनं गोपा कुर्वन्ति सन्तुष्टा भक्तियुक्ता सबन्धवा राजा दृष्ट्वा दर्पेण गतो ननां सब ततो गोपगणा सर्वे प्रसादं नृपसन्निधौ संस्थाप्य पुनरागत्य भक्त्या सर्वे ईशितम् इदं प्रसादं सन्तज्य राजा दुःखं वाप तस्य पुत्रशतं नष्टं धन्यधानादिकं च यत् सत्यदेवेन तत्सर्वं नाशितं मम निश्चितम् अत्रैव गच्छामि यत्र देवस्य पूजनम् इति सञ्चित्य मनसा यौ गोपालसन्निधौ ततो अस्यौ सत्यदेवस्य पूजां गोपगणैश्च भक्तिश्रद्धावन्दितो भूत्वा चकार विधिना निरपस्तदेव प्रसादेन धन पुत्रावन्दितो भवति लोके सुखं भुक्त्वा तत्पश्चात् पूरं यौ य इदं कुरुते सत्यव्रतं परमं दुर्लभं शृणोति च कथां पुण्यां भक्तियुक्ता फलप्रदां धन्यधनादिकं तस्य भवेत् सत्यप्रसादतः दरिद्रो लभते वीतं बधोमुच्य बन्धनात् भीतो भयात् प्रमुच्य सत्यमेव न संशय ईशितश्च फलं भुक्त्वा चयन्ते सत्पुरं वज्रेत् इति वा कथितं विप्रा सत्यनारायणव्रतं यत् कृत्वा सर्वमुक्तो भवति मानव विशेषतः कलियुगे सत्यपूजा फलप्रदा किंचित् कालं वदिष्यन्ति सत्यमीशमं तमेव हि सत्यनारायणं किंचित् सत्यदेवं तथा परे नानारूपधरो भूत्वा सर्वेषां ईशिताप्रदा भविष्यति कालो विष्णु सत्यरूपी सनातन य इदं पठते नित्यं शृणोति मुनिश्च उत्तमा तस्य नश्यन्ति पापानि सत्यदेव प्रसादता बोलिए श्री सत्यनारायण भगवान की जय। चलो लकड़ी लाओ।